शृणु विप्रेन्द्र पद्मायाः कवचं परमं शुभम् पद्मनाभेन यद्दत्तं ब्रह्मणेनाभिपद्मके सम्प्राप्य कवचं ब्रह्मा तत्पद्मे ससृजे जगत् पद्मालया प्रसादेन स लक्ष्मीको बभूव सः पद्मालया वरं प्राप्य पद्मश्च जगतां प्रभुः पद्येन पद्मकल्पे च कवचं परमाद्भुतम् दत्तं सनत्कुमाराय प्रियपुत्राय धीमते कुमारेण च यद्दत्तं पुष्कराय च नारद यद्धृत्वा पाठनात् ब्रह्मा सर्वसिद्धेश्वरो महान् परमैश्वर्य संयुक्तः सर्वसम्पत्समन्वितः यद्धृत्वा च धनाध्यक्षः कुबेरश्च धनाधिपः स्वयंभुवो मनुश्रीमान् पठनाद्धारणाद्यतः प्रियव्रतोत्तान पादौ लक्ष्मीवन्तौ यतो मुने पृथ्वीपतिः सद्यो यभवद्वारणाद्यतः कवचस्य प्रसादेन स्वयं दक्षः प्रजापतिः धर्मश्च कर्मणां साक्षीपाता यस्य प्रसादतः यद्धृत्वा दक्षिणे बाहौ विष्णु क्षीरोदशायितः भक्त्या विधत्ते कंठे च शेषो नारायणाशकः यद्धृत्वा वामनं लेभे कश्यपश्च प्रजापतिः सर्वदेवाधिप श्रीमान् महेन्द्रो धारणाद्यतः राजा मरुतो भगवान् भवद्धारणाद्यतः त्रैलोक्याधिपतिः श्रीमान् नहुषो यस्य धारणात् विश्वं विजिज्ञे खट्वाङ्गः पठनाद्धारणाद्यतः मुचुकुन्दो यतः श्रीमान् माधातृतनयो महान् सर्वसम्पत्पदस्यास्य कवचस्य प्रजापतिः ऋषिश्छन्दश्च बृहति देवी पद्मालया स्वयं धर्मार्थकाममोक्षेषु विनियोग प्रकीर्तितः पुण्यबीजं च महतां कवचं परमाद्भुतम् ॐ ह्रीं कमलवासिन्यै स्वाहा मे पातु मस्तकम् श्रीं मे पातु कपालं च लोचने श्रीं श्रियै नमः ॐ श्रीं श्रियै स्वाहेति च कर्णयुग्मं सदावतु ॐ श्रीं क्लीं महालक्ष्मी स्वाहा मे पातु नासिकाम् ॐ श्रीं पद्मालयाय च स्वाहा दन्तान् सदावतु ॐ श्रीं कृष्णप्रियायै च दन्तरन्ध्रं सदावतु ॐ श्रीं नारायणेशायै मम कण्ठं सदावतु ॐ श्रीं केशवकान्तायै मम स्कन्धं सदावतु ॐ श्रीं पद्मनिवासिन्यै स्वाहा नाभिं सदावतु ॐ ह्रीं श्रीं संसारमात्रे मम वक्षः सदावतु ॐ श्रीं ॐ कृष्णकान्तायै स्वाहा पृष्ठं सदावतु ॐ ह्रीं श्रीं श्रियै स्वाहा च मम हस्तौ सदावतु ॐ श्रीनिवासकान्तायै मम पदौ सदावतु ॐ ह्रीं श्रीं क्लीं श्रियै स्वाहा सर्वाङ्गं मे सदावतु प्राचां पातु महालक्ष्मीराग्नेयां कमलालया पद्मा मां दक्षिणे पातु नैऋत्यां श्रीर्हरिप्रिया पद्मालया पश्चिमे मां वायव्या
स्वयं उत्तरे कमला पातु च ईशान्यां सिन्धुकन्यका नारायणी च पातुर्ध्वमधो विष्णुप्रियावतु सन्ततं सर्वतः पातु विष्णु प्राणाधिका मम इति ते कथितं वत्स सर्वमन्त्रौघविग्रहं सर्वैश्वर्यप्रदं नावकवचं परमाद्भुतं सुवर्णपर्वतं गत्वा मृदुल्यं द्विजातये यत् फलं लभते धर्मी कवचेन ततोऽधिकम् गुरुमभ्यर्च विधिवत् कवचं धारयेत् यः कण्ठे वा दक्षिणे बाहौ स श्रीमान् प्रति जन्मनि अस्ति लक्ष्मीर्गृहे तस्य निश्चलाक्षतपूरुषं देवेन्द्रैश्चासुरेन् स सर्वपुण्यमाधीमा सर्वयज्ञेषु दीक्षितः स स्नातः सर्वतीर्थेषु यस्येदं कवचं गले यस्मै कस्मै न दातव्यं लोभमोहभयैरपि गुरुभक्ताय शिष्याय शरण्याय प्रकाशये इदं कवचमज्ञात्वा जपे लक्ष्मी जगत्प्रसून् कोटिसंख्यं प्रजप्तोति मन्त्र सिद्धिदायकः सम्प्राप्य कवचं ब्रह्मा तत्पद्मे ससृजे जगत् पद्मालया प्रसादेन स लक्ष्मीको बभूव सः पद्मालया वरं प्राप्य पद्मश्च जगतां प्रभुः पद्येन पद्मकल्पे च कवचं परमाद्भुतम् दत्तं सनत्कुमाराय प्रियपुत्राय धीमते कुमारेण च यद्दत्तं पुष्कराय च नारद यद्धृत्वा पाठनात् ब्रह्मा सर्वसिद्धेश्वरो महान् परमैश्वर्यसंयुक्तः सर्वसम्पत्समन्वितः यद्धृत्वा च धनाध्यक्षः कुबेरश्च धनाधिपः स्वयंभुवो मनुश्रीमान् पठनाद्धारणाद्यतः प्रियव्रतोत्तानपादौ लक्ष्मीवन्तौ यतो मुने पृथुपृथ्वीपतिः सद्यो यभवद्वारणाद्यतः कवचस्य प्रसादेन स्वयं दक्षः प्रजापतिः धर्मश्च कर्मणां साक्षीपाता यस्य प्रसादतः यद्धृत्वा दक्षिणे बाहौ विष्णु क्षीरोदशायितः भक्त्या विधत्ते कण्ठे च शेषो नारायणाशकः यद्धृत्वा वामनं लेभे कश्यपश्च प्रजापति सर्वदेवाधिप श्रीमान् महेन्द्रो धारणाद्यतः राजा मरुतो भगवान् भवद्धारणाद्यतः त्रैलोक्याधिपतिः श्रीमान् नहुषो यस्य धारणात् विश्वं विजिज्ञे खट्वाङ्गः पठनाधारणाद्यतः मुचुकुन्दो यतः श्रीमान् माधात्रितनयो महान् सर्वसम्पत्पदस्यास्य कवचस्य प्रजापतिः ऋषिश्छन्दश्च बृहती देवी पद्मालया स्वयं धर्मार्थकाममोक्षेषु विनियोग प्रकीर्तितः पुण्यबीजं च महतां कवचं परमाद्भुतम् ॐ ह्रीं कमलवासिन्यै स्वाहा मे पातु मस्तकं श्रीं मे पातु कपालं च लोचने श्रीं श्रियै नमः ॐ श्रीं श्रियै
ददाति च कर्णयुग्मं सदावतु ॐ श्रीं क्लीं महालक्ष्मी स्वाहा मे पातु नासिकाम् ॐ श्रीं पद्मालयायै च स्वाहा दन्तान् सदावतु ॐ श्रीं कृष्णप्रियायै च दन्तरन्ध्रं सदावतु ॐ श्रीं नारायणेशायै मम कण्ठं सदावतु ॐ श्रीं केशवकान्तायै मम स्कन्धं सदावतु ॐ श्रीं पद्मनिवासिन्यै स्वाहा नाभिं सदावतु ॐ ह्रीं श्रीं संसारमात्रे मम वक्षः सदावतु ॐ श्रीं ॐ कृष्णकान्तायै स्वाहा पृष्ठं सदावतु ॐ ह्रीं श्रीं श्रियै स्वाहा च मम हस्तौ सदावतु ॐ श्रीनिवासकान्तायै मम पदौ सदावतु ॐ ह्रीं श्रीं क्लीं श्रियै स्वाहा सर्वाङ्गं मे सदावतु प्राच्यां पातु महालक्ष्मीराग्नेयां कमलालया पद्मा मां दक्षिणे पातु नैदित्यां श्रीर्हरिप्रिया पद्मालया पश्चिमे मां वायव्यां पातु सा स्वयम् उत्तरे कमला पातु च ईशान्यां सिन्धुकन्यका नारायणी च पातुर्ध्वमधो विष्णुप्रियावतु सन्ततं सर्वतः पातु विष्णु प्राणाधिका मम इति ते कथितं वत्स सर्वमन्त्रौघविग्रहं सर्वैश्वर्यप्रदं नावकवचं परमाद्भुतं सुवर्णपर्वतं गत्वा मृदुल्यं धिजातये यत् फलं लभते धर्मी कवचेन ततोऽधिकम् गुरुमभ्यर्च विधिवत् कवचं धारयेत्तु यः कण्ठे वा दक्षिणे बाहौ स श्रीमान् प्रति जन्मनि अस्ति लक्ष्मीर्गृहे तस्य निश्चलाक्षतपूरुषं देवेन्द्रैश्चासुरेन् स सर्वपुण्यमाधीमा सर्वयज्ञेषु दीक्षितः स स्नातः सर्वतीर्थेषु यस्येदं कवचं गले यस्मै कस्मै न दातव्यं लोभमोहभयैरपि गुरुभक्ताय शिष्याय शरण्याय प्रकाशये इदं कवचमज्ञात्वा जपे लक्ष्मी जगत्प्रसून् कोटिसंख्यं प्रजप्तोति मन्त्र सिद्धिदायकः सम्प्राप्य कवचं ब्रह्मा तत्पद्मे ससृजे जगत् पद्मालया प्रसादेन स लक्ष्मीको बभूव सः पद्मालया वरं प्राप्य पद्मश्च जगतां प्रभुः पद्येन पद्मकल्पे च कवचं परमाद्भुतम् दत्तं सनत्कुमाराय प्रियपुत्राय धीमते कुमारेण च यद्दत्तं पुष्कराय च नारद यद्धृत्वा पाठनात् ब्रह्मा सर्वसिद्धेश्वरो महान् परमैश्वर्यसंयुक्तः सर्वसम्पत्समन्वितः यद्धृत्वा च धनाध्यक्षः कुबेरश्च धनाधिपः स्वयंभुवो मनुश्रीमान् पठनाद्धारणाद्यतः प्रियव्रतोत्तान पादौ लक्ष्मीवन्तौ यतो मुने पृथुपृथ्वीपतिः सद्यो यभवद्वारणाद्यतः कवचस्य प्रसादेन स्वयं दक्षः प्रजापतिः धर्मश्च कर्मणां साक्षी पाता यस्य प्रसादतः यद्धृत्वा दक्षिणे बाहौ विष्णु क्षीरोदशायितः
भक्त्या विधत्ते कण्ठे च शेषो नारायणाशकः यद्धृत्वा वामनं लेभे कश्यपश्च प्रजापतिः सर्वदेवाधिप श्रीमान् महेन्द्रो धारणाद्यतः राजा मरुतो भगवान् भवद्धारणाद्यतः त्रैलोक्याधिपतिः श्रीमान् नहुषो यस्य धारणात् विश्वं विजिज्ञे खट्वाङ्गः पठनाधारणाद्यतः मुचुकुन्दो यतः श्रीमान् माधातृतनयो महान् सर्वसम्पत्पदस्यास्य कवचस्य प्रजापतिः ऋषिश्छन्दश्च बृहति देवी पद्मालया स्वयं धर्मार्थकाममोक्षेषु विनियोग प्रकीर्तितः पुण्यबीजं च महतां कवचं परमाद्भुतम् ॐ ह्रीं कमलवासिन्यै स्वाहा मे पातु मस्तकं श्रीं मे पातु कपालं च लोचने श्रीं श्रियै नमः ॐ श्रीं श्रियै स्वाहेति च कर्णयुग्मं सदावतु ॐ श्रीं क्लीं महालक्ष्मी स्वाहा मे पातु नासिकाम् ॐ श्रीं पद्मालयायै च स्वाहा दन्तान् सदावतु ॐ श्रीं कृष्णप्रियायै च दन्तरन्ध्रं सदावतु ॐ श्रीं नारायणेशायै मम कण्ठं सदावतु ॐ श्रीं केशवकान्तायै मम स्कन्धं सदावतु ॐ श्रीं पद्मनिवासिन्यै स्वाहा नाभिं सदावतु ॐ ह्रीं श्रीं संसारमात्रे मम वक्षः सदावतु ॐ श्रीं ॐ कृष्णकान्तायै स्वाहा पृष्ठं सदावतु ॐ ह्रीं श्रीं श्रियै स्वाहा च मम हस्तौ सदावतु ॐ श्रीनिवासकान्तायै मम पदौ सदावतु ॐ ह्रीं श्रीं क्लीं श्रियै स्वाहा सर्वाङ्गं मे सदावतु प्राचां पातु महालक्ष्मीराग्नेयां कमलालया पद्मा मां दक्षिणे पातु नैऋत्यां श्रीहरिप्रिया पद्मालया पश्चिमे मां वायव्यां पातु सा स्वयम् उत्तरे कमला पातु च ईशान्यां सिन्धुकन्यका नारायणी च पातुर्ध्वमधो विष्णुप्रियावतु सन्ततं सर्वतः पातु विष्णु प्राणाधिका मम इति ते कथितं वत्स सर्वमन्त्रौघविग्रहं सर्वैश्वर्यप्रदं नावकवचं परमाद्भुतं सुवर्णपर्वतं गत्वा मृदुल्यं द्विजातये यत् फलं लभते धर्मी कवचेन ततोऽधिकम् गुरुमभ्यर्च विधिवत् कवचं धारयेत्तु यः कण्ठे वा दक्षिणे बाहौ स श्रीमान् प्रति जन्मनि अस्ति लक्ष्मीर्गृहे तस्य निश्चलाक्षतपूरुषं देवेन्द्रैश्चासुरेन् स सर्वपुण्यमाधीमान् सर्वयज्ञेषु दीक्षितः स स्नातः सर्वतीर्थेषु यस्येदं कवचं गले यस्मै कस्मै न दातव्यं लोभमोहभयैरपि गुरुभक्ताय शिष्याय शरण्याय प्रकाशये इदं कवचमज्ञात्वा जपे लक्ष्मी जगत्प्रसून् कोटिसंख्यं प्रजप्तोति मन्त्र सिद्धिदायकः इति श्रीब्रह्मवैवर्ते महापुराणे तृतीये गणपतिखण्डे नारद-नारायण संवादे श्रीलक्ष्मी कवचवर्णनम् नामाष्टात्रिंशत्तमोऽध्यायः।
अध्याय